अथश्रीदेथर्वशीर्षं ओं भद्रंकर्णेसृणुया मेवा भद्रम पश्येम्श्रा स्थिस्तुवागुंसनो यसेम देवित यदा स्वस्ति न इंद्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्थार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः हरिः ॐ ॐ सर्वे वै देवा देवे मुपतस्तु कासित्वं महादेवीति साब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगते शून्यं च शून्यं च अहमानन्दानन्दौ अहं विज्ञानविज्ञाने अहं ब्रह्मा ब्रह्मणे वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक्षाहम् अहं रुद्रेभिर्वसुभिश्चरामे अहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणा उभौ अहम् इन्द्राग्ने अहमश्विना उभौ अहं सोमं त्वष्टारं पोषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणंह विस्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्रेसङ्गमनिवसूनां चिकित् प्रथमा प्रथमायज्ञियानाम् अहं सुवेपितरमस्य मूर्धन्ममयो निरप्स्वन्तः समुद्रे य एवं वेद सदैवीं सम्पदमाप्नोति ते देवा अब्रवन् नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मतां तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणं प्रपद्यामहे सुरान्नाश ते नमः देवें वाचमजनयं ददेवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रे शमोर्जं दुहानाधेऽनुर्वागस्मानुपसुष्टुतै कालरात्रें ब्रह्मस्तुतां वैष्णवें स्कन्दमातरं सरस्वतीमदितं दक्षदुहितरं। नमामः पावनां शिवां महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवे प्रचोदयादे। अदितिर्यजनिष्टदक्षया दुहिता तव ताम् देवा भद्रा अमृतबन्धवः कामो यो निक्कमला वज्रपा निर्गुहा हसा पुनर्गुहा पुनर्गुहासकला मायया मायया च पुरोच्यैषा विश्वमातादिविद्योम् एषा आत्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्भाणधरा एषा श्रीमहाविद्या य एवं वेद तरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः सैषाष्टौ वसवः सैषा सैषा द्वादशादित्याः सैषा विश्वे देवाः सो सैषा विश्वे देवाः सोमपा असोमपाश्च सैषा यातु धाना असुरारक्षांसि पिशा च यक्षासिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्मविष्णुरुद्ररूपिणी सैषा प्रजापतेन्द्रमनवः सैषा ग्रहनक्षत्रज्योतींषी कलाकाष्ठादिकालरूपिणीं सामहं प्रणोमि नित्यम् पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवाम् वेति वीतिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजम् सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यत शुद्धचेतसः ध्यायन्ति परमानन्दमयाज्ञानाम्बुराशयः वाङ्मया ब्रह्मसोस्तस्मात् षष्ठं वक्रसमन्वितं। सूर्यो वामश्रोत्रबिन्दुसंयुक्तष्टातृतीयकः नारायणेन सम्मिश्रो वायुश्चाधरयुक्ततः विच्छेन वार्णकोर्नस्यान्महदानन्ददायकः हृत्पुण्डरेकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्कुशधरां सौम्यां वरदा त्रिनेत्रां रक्तवसनां भक्तकामधुगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीम् यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अग्नेया यस्या नन्दो न लभ्यते तस्मादुच्यते अनन्दा यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्य यस्य जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणे तस्मादुच्यते नैका अत एवोच्यते अग्नेयानन्ता लक्ष्यै जैका नकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणीं ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरम् नास्ति शैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभेतोऽहं संसारार्णवतारिणीम् इदम् अथर्वशीर्षम् योधेते स पञ्चाथर्वशीर्षजपफलमाप्नोते इदम् अथर्वशीर्षमज्ञात्वा योर्चाम् स्थापयति शतलक्ष्यं प्रजप्त्वापि सोर्चासिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चिर्याविधि स्मृतः दशवारं पठेद्यस्तु सद्यः पापैः प्रमुच्यते महादुर्गाणि तरदे महादेव्याः प्रसादतः सायमधेयानो देवसकृतं पापं नाशयति प्रातरधेयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुङ् प्रयुङ्ा नो अपापो भवति निशिधेतुर्यसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवसान्निध्यं भवति णप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमश्विन्यां महादेवे सन्निधौ जप्त्वा महामृत्यन्तरति स महामृत्यन्तरति य एवं वेद इत्युपनिषदे ॐ भद्रं कर्णेऽभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः थेरा रंगे एष दुष्ट वागम सस्तनो भेह यसे मदे वहिताय यदायो हु स्वस्तिनायन्द्रो व्रत्धश्रवा स्वस्तिनः पोषा विश्ववेदा स्वस्तिनः स्थारिक्षो अरिष्टने मेह स्वस्तिनः अब्रहस्पदर्दधादु ओम शान्तिशान्तिशान्ते हे हरि हे ओम श्रीगुरु नमः Let it hit. Boom.